पुनः शेखरस्थं कारक प्रकरणं तत्रापि द्वितीयार्थे विभक्ति विचार संबंधी विषय तत्वं भवतां पुरतः अहं समुपस्थापयामि। ह्यः सर्वैरपि भवद्भिः कर्मसंज्ञा विधायक सूत्रस्य विशिष्टं व्याख्यानं यत्किमपि अनुभूतं स्वान्तः सुखाय तुलसी इति धिया सूत्रस्य विशिष्टं व्याख्यानं मया उपस्थापितं। पुनः संक्षेपेण सूत्रस्य विशिष्टवाक्यार्थबोधं संस्मारयित्वा पुनः अग्रिमां पंक्तिम् अग्रिमं च व्याख्यानं समुपस्थापयामि। तत्र कर्तुरीप्सिततमं कर्म इति सूत्रस्य लघुशब्देन्दुशेखरे बृहद् व्याख्यानं क्रमशः आगतं वर्तते। क्रमेण यदा ग्रंथं वयं पठामः तदा बहूनि एतादृशानि वाक्यानि आगच्छन्ति येषां वाक्यानां व्याख्यानं शेखरकारेण विशिष्टवैदुष्येण कृतं। तत्सर्वेषां वाक्यानां ग्रन्थविभेदनपुरस्सरं व्याख्यानमस्माभिः अनुष्ठीयते। तत्र सूत्रार्थस्माभिः सम्पादितः प्रकृतधातुपात्त प्रधानीभूत व्यापाराश्रयाभिन्न आश्रयः इति अर्थः कर्तुः इति पदस्य मया व्याख्यानं विहितमासीत्। तत्र सर्वेषां पदानां यो हि अर्थः भवति तेषाम् अर्थानाम् अन्वयपुरस्सरं यो हि सूत्रार्थः सम्पन्नः तम् इदानीं संक्षेपेण उपस्थापयामि। प्रकृतधातुपात्त प्रधानीभूत व्यापाराश्रयाभिन्न आश्रय वृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तन्निरूपिता विषयताशाली यत् कारकं तादृशं कारकं कर्मसंज्ञकं भवति। तत्रापि वैशिष्ट्यं स्ववाचक धातुवाच्यत्व स्वप्रयोज्यत्व उभय संबंधेन स्ववाचक धातुवाच्यत्वमयं संसर्गः सूत्रस्थ कर्तृग्रहण महिम्ना लब्धः एवं स्वप्रयोज्यत्वित्याकारकः संबंधः तमपग्रहण बलात् तमपग्रहण महिम्ना च अस्माभिः लब्धः इति समन्वयश्च पूर्वस्मिन् दिने अस्माभिः कृतः। इदानीम् अग्रे तावद् अहं शेखरग्रन्थम् उपस्थापयामि। भवन्तः सर्वे सावधानेन शृण्वन्तु। शेखरकारः किं कथयितुम् इच्छति? सर्वप्रथमं शेखरकारः कीदृशीं प्रतिज्ञां करोति अस्मिन् सूत्रे? तर्हि ग्रन्थे कर्तुरीप्सिततमं कर्मिति सूत्रस्य व्याख्यावसरे नागेशभट्टः किं प्रतिपादयति? नागेशभट्टः कथयति ईप्सित शब्दः अत्र क्रियापरः नाभिप्रेतपरः रूढः। ईप्सित शब्दः अत्र क्रियापरः नाभिप्रेतपरः रूढः। यथा पाचक शब्दः क्रियापरः पाठक शब्दः क्रियापरः तथैव ईप्सितं शब्दः अपि ईप्सित शब्दोपि क्रियापरः न अभिप्रेतपरः रूढः इति प्रतिज्ञातं नागेशेन। सर्वप्रथमम् अस्मिन् शेखरे ग्रन्थे कर्तुरीप्सिततमं कर्मिति सूत्रस्य व्याख्यावसरे तैः वाक्यं यदुक्तं तद् वाक्यम् अहं भवतां पुरतः उपस्थापयामि। शेखरकारः वाक्यं वदति ईप्सित शब्दः क्रियापरः नाभिप्रेतपरः रूढः। तर्हि अभिप्रेतपरः रूढः ईप्सित शब्दः नास्ति, अभी तु पाचक पाठकवत् क्रियापरः। क्रियापरः इत्यस्य अर्थः तत्र कश्चन धातुः कश्चन प्रत्ययः इति दिशा तत्र यौगिकः योगः यौगिकः शब्दः। चतुष्टयी शब्दानां प्रवृत्तिः क्रियाशब्दः जातिशब्दः यदृक्षा शब्दः गुणशब्दः तथैव एतादृशेषु शब्देषु अत्र शब्दः ईप्सित शब्दः क्रियापरः। यथा महाभाष्यकारः पस्पशान्निके कथयति चतुष्टयी शब्दानां प्रवृत्तिः चत्वारः तादृशाः शब्दाः भवन्ति क्रियाप्रवृत्तिनिमित्तकाः गुणप्रवृत्तिनिमित्तकाः जातिप्रवृत्तिनिमित्तकाः यदृक्षा भूताः शब्दाः भवन्ति। एतेषु चतुर्षु शब्देषु सत्सु कर्तुरीप्सिततमं कर्मिति सूत्र घटक ईप्सित शब्दः योगः क्रियाप्रवृत्तिनिमित्तपरः क्रियां प्रवृत्तिनिमित्तीकृत्य एतत् शब्दः अत्र आगतः। तर्हि क्रियापरः इत्यस्य अभिप्रायः अभिप्रेतपरो नास्ति इति निषेधः। तर्हि नागेशस्य निषेधे अधिकं तात्पर्यं यतो हि कोशादौ ईप्सित शब्दः अभिप्रेतपरेपि मिलति। ईप्सित शब्दः अभिप्राय
मनः ईप्सित पदार्थम बोधयितुमपि कोशे आगच्छति। यथा कश्चित् कथयति मम इदम अभीष्टम, मम इदम अभीप्सितम वर्तते। मम इदम अभीप्सितम वर्तते इत्यस्य अर्थः ममाभिप्रेतम। तर्हि मम अभीप्सितम ममाभिप्रेतम इत्यादिषु इत्यादि लोके प्रसिद्धः यः शब्दः ईप्सित शब्दः सः अभिप्राय विशेषं बोधयति, मनः संकल्पित पदार्थं बोधयति, मनः ईप्सितं पदार्थं बोधयति। एवं भूतः ईप्सित शब्दः अत्र सूत्रे नास्ति। तत्र किं प्रमाणं? नागेशेन किमपि प्रमाणं नोपस्थापितं। यतो हि लोकव्यवहारे शास्त्रे च ईप्सित शब्दस्य प्रवृत्तिः द्विधा दृश्यते। एकः पाचक पाठकवत् क्रिया प्रवृत्ति निमित्तकः, एकस्तावत् अभिप्रेत परः क्रिया प्रवृत्ति निमित्तकः नास्ति रूढ़ः। तत्र रूढ़ी शक्तिः वर्तते। किंतु भाष्य प्रामाण्यात् अत्र योगात् रूढ़िर्बलीयसे इति न्यायः बाध्यते। बाध्यते अयं न्यायः अस्माभिः। योगात् रूढ़िर्बलीयसे किं प्रामाण्यम्? एतस्य न्यायस्य बाधने भाष्य प्रामाण्यम्, लक्ष्य प्रामाण्यम्। तर्हि नागेश भट्टः भाष्यं मनसि कृत्य लक्ष्यं च मनसि कृत्य इदानीं निषेधति आदौ अत्र कोशादि प्रसिद्धः अभिप्रेतपरः कश्चित् रूढ़ः रूढ़िशक्ति विशिष्टः ईप्सित शब्दः अत्र सूत्रे न ग्राह्यः भाष्य प्रामाण्यात्। यौगिकः योगः शब्दः ग्राह्यः भाष्य प्रामाण्यात्। अतः योगात् रूढ़िर्बलीयसे इति न्यायः अत्र नाङ्गीक्रियते अस्माभिः इति नागेशस्य हार्दम्। तत्र किमस्ति तद्भाष्यं? यद्भाष्यं प्रमाणं वर्तते यत् ईप्सित शब्दः क्रिया प्रवृत्ति निमित्तकः, तादृशं भाष्यं किमस्ति? तद्भाष्यम् इदानीं नागेशः मूले नोपस्थापयति। किन्तु बहुवीषु टीकासु अनेकासु टीकासु एतस्मिन् विषये प्रमाणत्वेन भाष्यं तावत् उपन्यस्तं टीकाकृतिभिः। तर्हि तद्भाष्यं वारणार्थानाम् ईप्सितः इति सूत्रे भगवान् भाष्यकारः वदति। तस्मिन् सूत्रे भगवान् भाष्यकारः निर्णेतुं तावत् ईहते यत् ईप्सित शब्दः क्रियाप्रवृत्ति निमित्तकः व्याकरणशास्त्रे ग्राह्यः, आहोस्यत् अभिप्रेत परः रूढ़ः ईप्सित शब्दः ग्राह्यः। एतत् सर्वं सन्दर्भीकृत्य भगवान् भाष्यकारः वारणार्थानाम् ईप्सितः इत्यस्मिन् सूत्रे अत्र प्रतिपादयति। तदेव भाष्यम् इदानीम् उपजीव्यं वर्तते यत्र सूत्रे यत्र ईप्सित शब्दः अभिप्रेत परः न ग्राह्यः वारणार्थानाम् ईप्सितः सूत्रभाष्य प्रामाण्यात्। तर्हि तस्मिन् भाष्ये किमागतम्? इदानीं तद्भाष्यम् भवतां पुरतः उपस्थापयामि। पश्यन्तु भवन्तः भाष्यस्य योजना कीदृशी वर्तते। इदं भाष्यं सर्वत्र लिखितं, किन्तु भाष्यस्य योजना कीदृशी करणीया, भाष्यं कथम् अस्मन् मते आगच्छेत् इति योजना कथं भूता करणीया, एतत् सर्वं बोधयितुम् अहं तद्भाष्यम् उपस्थापयामि। वारणार्थानाम् ईप्सितः सूत्रभाष्ये भगवान् भाष्यकारः आदौ पाणिनिं पृच्छति, भगवन्तं पाणिनिं पृच्छति यत् अस्य सूत्रस्य उदाहरणं किम्। वारणार्थानाम् ईप्सितः इति सूत्रस्य किम् उदाहरणं, पाणिनिं किम् उदाहरणं पाणिनिम् इच्छति एतस्य सूत्रस्य। तदा स्वयमेव भगवान् भाष्यकारः कथयति, मन्येऽहम् एतस्य वारणार्थानाम् ईप्सितः इति सूत्रस्य उदाहरणं मासेभ्यः गां वारयति। वारणार्थानाम् ईप्सितः सूत्रस्य उदाहरणं पृच्छति, तदनन्तरं स्वयमेव उत्तरयति मासेभ्यः गां वारयति इत्युक्त्वा इदम् उदाहरणम् इत्युक्त्वा अग्रे कथयति भाष्यकारः, भवेद् यस्य मासाः तस्य ईप्सिताः न तस्य गावः ईप्सिताः। यस्य मासाः, यस्य जनस्य मासाः वर्तन्ते ते मासाः तस्य जनस्य कृते ईप्सिताः, गावः ईप्सिताः न सन्ति। यस्य कस्यचित् स्वामिनः क्षेत्रं वर्तते क्षेत्रीयाः ये मासाः वर्तन्ते क्षेत्रस्थाः तस्य स्वामिनः ते मासाः ईप्सिताः, यतो हि एते मासाः तदीयाः वर्तन्ते, गावस्तु परकीयाः, अतः नैव ईप्सिताः। अत्र भाष्यस्य किं तात्पर्यमासीत्? ययोभ्यो गां मासेभ्यः गां वारयति इत्यस्मिन् प्रसंगे भवेद् यस्य मासाः न गावः तस्य मासाः ईप्सिताः, यस्य तु गावः तस्य गावः ईप्सिताः न मासाः।
ध्यानं देयं। ययेभ्यः मासेभ्यः गां वारयति इत्यत्र यस्य गावः तस्य गावः ईप्सिताः, यस्य मासाः तस्य मासा ईप्सिताः, यस्य मासा ईप्सिताः तस्य गावः न ईप्सिताः, यस्य गावः ईप्सिताः तस्य मासा न ईप्सिताः इति भाष्यकृता उक्तम्। एतत् अनन्तरं भगवान् भाष्यकारः कथयति, नहि नहि एवं नास्ति। यस्य मासाः भवेद्यस्य मासाः तस्य ईप्सिता एव मासाः न तु गावः, यस्य गावः तस्य मासा न ईप्सिताः इति न, अपितु यस्य गावः तस्यापि मासा एव ईप्सिताः। मासेभ्यः गां वारयति इत्यत्र यस्य कस्यचित् पुरुषस्य गावः तस्य मासाः एव ईप्सिताः न गावः, यस्य मासा तस्य तु मासा ईप्सिताः, किन्तु यस्य गावः तस्य मासाः एव ईप्सिताः, मासाः एव ईप्सिताः इति भाष्यकारः वदति, मासाः एव ईप्सिताः। तर्हि मासाः एव ईप्सिताः यस्य गावः, अत्र एवकारः भिन्नक्रमः, तत्र यत्र पठितः ततः ततो अन्यत्र अन्वेति एवकारः। तत्र कुत्र पठितः तस्य मासाः एव ईप्सिताः, मासपद सन्निधाने एवकारः पठितः, तस्य अन्वयः अन्यत्र वर्तते। अन्यत्र कुत्र? ईप्सित पदार्थेन साकम्। यदि ईप्सित पदार्थेन साकम् एवकारस्य अन्वयः, तर्हि वाक्ययोजना एतादृशी भवति यत् यस्य गावः तस्य मासाः ईप्सिताः एव इति योजना भवति। यस्य गावः क्षेत्रं कस्यचिदन्यस्य, मासाः कस्यचिदन्यस्य, किन्तु यस्य गावः तस्य मासाः ईप्सिताः एव। कथम्? अग्रे भाष्यकारः पृच्छति, कथं यस्य गावः तस्य मासाः ईप्सिताः एव, कथं? भाष्यकारः कथयति, ईप्सित शब्दः क्रियापरः नाभिप्रेतपरः। तर्हि अभिप्रेतपरं मत्वा प्रश्नः, कथं यस्य गावः तस्य मासाः ईप्सिताः इति अभिप्रेतपरं मत्वा प्रश्नः। यदि ईप्सित शब्दः यदा अभिप्रेतपरः तदा तस्य पुरुषस्य गावः एव अभिप्रेताः भवन्ति न मासाः इति मत्वा प्रश्नः। क्रियापरम आदाय आप धा सनन्तात् सन प्रत्यांत ईप्सित शब्दः क्रियापरः इति आदाय तस्य यस्य गावः तस्य पुरुषस्य मासाः ईप्सिता एव इति क्रियापरत्वमादाय तस्यापि पुरुषस्य मासाः एव ईप्सिताः इति इत्युत्तरम्। तर्हि क्रियापरत्वमादाय कथम् उत्तरम्? यस्य गावः तस्य मासाः एव ईप्सिताः, तस्य मासाः ईप्सिताः एव एवकारः भिन्नक्रमः। एवकारेण तत्र यस्य गावः तस्य मासाः ईप्सिताः एव अनीप्सिताः इति वक्तुम् अशक्यम्। ईप्सिताः एव निश्चयेन तस्य ईप्सिताः मासाः एव। तर्हि क्रियापरत्वम् आदाय क्रियापरत्वं यदा ईप्सित शब्दः तदा कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यता तस्यापि। तत्र कर्तृवृत्ति यः कर्ता मासेभ्यः गां वारयति यः कश्चित् कर्ता तद्वृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यता मासस्यैव यस्य गावः तस्यापि तस्यापि कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यत्वं मासे एव। समन्वयः यथा कर्ता देवदत्तः मासेभ्यः गां वारयति, अत्र देवदत्तः कर्ता। ईप्सित शब्दः क्रियापरः। आप धातु सन प्रत्यय आक्ता प्रत्यय इति रीत्या ईप्सित शब्दः क्रियापरः। तस्य अर्थः केन ईप्सिताः? करणाकांक्षया उपस्थितत्वात् कर्तृवृत्ति व्यापारेण ईप्सिताः। व्यापारद्वारक ईप्सितत्वं ग्राह्यं। तर्हि व्यापारद्वारक यदि ईप्सितत्वं ग्राह्यं तर्हि कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्यता साली यत् तत् ईप्सितं। तर्हि कर्ता देवदत्तः, तद्वृत्ति व्यापारः अंतिम व्यापारः, उत्तरदेश संयोगानुकूल व्यापारः, भावानुकूल व्यापारः अंतिम व्यापारः। तादृश व्यापार विशिष्टं फलं संयोगः अभावश्च। यदि संयोगः अभावश्च फलं तर्हि फलाश्रयत्वेन इच्छोद्देश्यता इच्छोद्देश्यताशाली तत्र मासाः एव वर्तन्ते न तु गावः। यतोहि गोवृत्ति व्यापारः उत्तरदेश संयोगानुकूल व्यापारः,
तद अभावानुकूल व्यापारः देवदत्त वृत्ति व्यापारः। देवदत्त वृत्ति व्यापारेण तत्र विशिष्टं यत् फलं तद उभयं फलं विशिष्टं तादृश व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्यसता तस्य कर्तुः इयं वर्तते इच्छा अयं मासः मदवृत्ति व्यापारजन्य फलवान् भवतु। एतादृशीम् इच्छाम् एतादृशी या इच्छा तदीय इच्छोद्यसता शाली मासः अतः क्रियापरत्वे मासस्यैव ईप्सितत्वं न गोः एतावता एतद् भाष्यानुरोधेन यह भाष्य संदर्भः भवतां पुरतस्माभिः उपस्थापितः तद् भाष्यानुरोधेन एतद् आगच्छति यत् कर्तुईप्सितं तमं कर्म इत्यस्मिन् सूत्रे ईप्सित शब्दः क्रियाप्रवृत्ति निमित्तकः न अभिप्रेत परः रूढ़ः कोशादौ प्रसिद्धिः अभिप्रेत परक शब्दस्य अस्तिति सः शब्दः अत्र न ग्राह्यः भाष्य प्रामाण्यात्। अतएव कर्तरि षष्ठी यदि अभिप्रेत परः रूढ़ः कोशादि प्रसिद्धः अभिप्रेत परः रूढ़ः योगाद्रूढ़िर्बलीयसीति न्यायः अत्र प्रवर्तेत भाष्यं न स्यात् तदा कर्तु इत्यत्र षष्ठी शेषे षष्ठी स्यात् कर्तरि षष्ठी न स्यात्। यदि कर्तरि षष्ठी न स्यात् तदा कर्तृ वृत्ति यह अभिप्रेत पदार्थः कर्तृ संबंधी यह अभिप्रेत पदार्थः तस्यैव कर्म संज्ञा स्यात् तदा दोषः आगच्छेत घटे नैल्यं करोति इति लक्ष्या सिद्धिः। कर्तृवृत्ति अभिप्रेतः पदार्थः घटः अयं घटः नैल्यवान् इत्याकारक यह अभिप्रायः कस्यचित् आचार्यस्य तदा अभिप्रेतः अभिप्राय विषयीभूतः पदार्थः घटः तदा परत्वात् अधिकरणत्वं बाधित्वा परत्वात् घटस्य कर्मत्वं स्यात्। अतएव अभिप्रेत परः शब्दः नाङ्गीकर्तव्यः लक्ष्यानुरोधात् भाष्य प्रामाण्यात् अत्र अभिप्रेत परः न ग्राह्यः क्रियापरः ग्राह्यः। क्रियापरत्वे यदि ईप्सित शब्दः क्रियापरो भवति तदा तत्र अक्ता प्रत्ययः आगच्छति। आपनोते सनन्तात् कर्मणि अक्ता प्रत्ययः आपनोते सनन्तात् आप धात्वर्थः सम्बन्धः सनर्थिच्चा अक्ता प्रत्ययः विषयताश्रय तर्हि एतादृशी स्थितिः। तर्हि अक्ता प्रत्ययः मति बुद्धि पूजार्थेभ्यश्चित् सूत्रेण अतएव अक्तश्च वर्तमाने सूत्रेण कर्तरि षष्ठी आगच्छति। अन्यथा यदि अभिप्रेत परः स्यात् तदा कर्तरि षष्ठी न स्यात् अक्ता प्रत्ययस्य अभावात् एवञ्च शेषे षष्ठी शेषे सूत्रेण शेषे षष्ठी स्यात् शेषस्य वृत्तिरूपः तदा कर्तृवृत्ति अभिप्राय विषयस्य अभिप्रेतस्य अभिप्राय विषयीभूतस्य पदार्थस्य कर्म संज्ञा स्यात्। कर्तृवृत्ति अभिप्राय विषयीभूत पदार्थः घटे नैल्यं करोति तत्र घटस्यैव कर्मत्वं स्यात् अन्यस्य कर्मत्वं न स्यात् इति महान् दोषः। एतत् सर्वं दोषं मनसि कृत्य भाष्यं च मनसि कृत्य अत्र नागेशभट्टः प्रतिज्ञायते नागेशभट्टः प्रतिजानाति यत् ईप्सित शब्दः क्रियापरः नाभिप्रेतपरः रूढः इति नागेशेन प्रतिज्ञातम् आदौ। शेखरस्य प्रथमा पंक्तिः अस्य सूत्रस्य प्रतिज्ञा मूलिका इयं पंक्तिः। यथा लघु सिद्धांत कौमुदीं भवन्तः पठन्ति कौमुद्याः अध्ययन काले भवन्तः पठन्ति यदि आदौ वरदराज भट्टाचार्यः प्रतिज्ञां करोति इति माहेश्वराणि सूत्राणि अनादि संज्ञार्थान् इति प्रतिज्ञावाक्यम् एवञ्च एषाम् अकारादिषु अकारा उच्चारणार्थान् लणमद् सर्वं प्रतिज्ञावाक्यम्। केवलं प्रतिज्ञां करोति किंतु न केवलं प्रतिज्ञा कार्यं शेष्यति लक्षण प्रमाणाभ्यां विना तथैव नागेशः अत्रापि प्रतिज्ञां करोति ऐप्सित शब्दः क्रियापरः नाभिप्रेतपरः केवलं कथनमात्रेण प्रतिज्ञामात्रेण लक्ष्य सिद्धिर्न भवति लक्षण प्रमाणाभ्यां विना। अतएव प्रमाणम् अपि मया उपन्यस्तं भाष्यम् एवञ्च लक्ष्यासिद्धिभूतम् अपि प्रमाणम् अपि उपन्यस्तं। टीकादि ग्रन्थेषु यत् लक्ष्यासिद्धिरूपं दोषं तावत् दत्तवान् टीकाकारः तदपि पक्षः अस्माभिः उपस्थापितः सोऽपि पक्षः। तर्हि एतद्दिशा नागेशस्य प्रतिज्ञावाक्यस्य साफल्यम् आगतम्। किञ्च अतएव नागेशभट्टः कथयति अस्पष्टञ्च इदं वारणार्थानाम् इत्यत्र भाष्य कैयटयोः। वारणार्थानाम् ईप्सितः सूत्रे भाष्ये कैयटे च यद्यदागतं तत्सर्वं मया उपस्थापितम्। अभिप्रेतपरं मत्वा प्रश्नः क्रियापरम् आदाय भाष्यकारः उत्तरयति इति दिशा तत्र क्रियापरकत्वं साधितं नागेशेन। अतएव अग्रे नागेशः कथयति कर्तुः इत्यत्र अक्तस्य वर्तमाने षष्ठी। कथं ग्रन्थस्य सन्दर्भः अग्रे कथयति नाभिप्रेतपरः वारणार्थानां सूत्र प्रामाण्यात् पुनः योजयति कर्तुः इत्यत्र अक्तस्य वर्तमाने इति कर्तरि षष्ठी। कथं यदि क्रिया शब्दः न स्यात्
भाष्य प्रामाण्य तथा कर्तु इति सूत्रेण अक्तश्च वर्तमाने कर्तरि षष्ठी इति कथनस्य कोपयोगः स्यात्। अतएव नागेशा सर्वं मनसि कृत्य वदति नाभिप्रेत परः अतएव क्रिया प्रवृत्ति निमित्तका अतएव कर्तरि षष्ठी। अन्यथा यदि अभिप्रेत परः स्यात् तदा कर्तरि षष्ठी न स्यात् शेषे षष्ठी स्यात्। शेषः संसर्गः सम्बन्धः सचवृत्ति रूपः तर्हि कर्तृवृत्ति अभिप्राय विषयीभूतस्य कर्म संज्ञा स्यात् जेन घटे नैल्यं करोति इत्यादौ दोषः स्यात्। अतः अयं दोषः न स्यात् भाष्यं विरुद्धं न स्यात् तत्सर्वम् एवं कृत्वा इदानीं कथयति कर्तु इत्यत्र अक्तश्च वर्तमाने इति सूत्रेण कर्तरि षष्ठी तस्मात् गस प्रत्ययार्थः कर्ता कर्तृपदार्थः कर्ता उभयोः कथमन्वयः सर्वं मया व्याख्यातं ह्यः। अग्रे अक्तश्च वर्तमाने इति सूत्रेण कर्तरि षष्ठी कुत्र कर्तु इत्यत्र कथम अक्ता प्रत्ययः कस्मादागतः केन धातुना अयं प्रत्ययः आगतः यतोहि कृत प्रत्ययानाम् उद्देश्यता धातौ वर्तते सच धातुः कः। अतः नागेशः अग्रे संदर्भमेव गृहीत्वा वदति द्रष्टव्यं श्रीमद्भिः कथं भूतः संदर्भः संदर्भ विरुद्धः कुत्रापि नास्ति। सः कथयति अक्तश्च वर्तमाने इति सूत्रेण कर्तरि षष्ठी किन्तु अक्तश्च वर्तमाने सूत्रे सूत्रं तदैव प्रवृत्तं भविष्यति यदा कश्चन धातुः तस्मात् धातोः अक्ता प्रत्ययः स्यात् तदैव इयं प्रतिज्ञाता सिद्ध्या भविष्यति अक्तश्च वर्तमाने सूत्रात् षष्ठी। अतएव अग्रे कथयति आपनोते सनन्तात् आपनोते सनन्तात् आपनोते इत्यस्य अर्थः आप लिव्याप्तौ इत्यस्मात् धातोः सन प्रत्ययः एवंच अग्रे कथयति मति बुद्धि पूजार्थेभ्यः इति सूत्रेण कर्मणि अक्ताः तर्हि कर्मणि अक्ता प्रत्ययः कथम यतोहि तैः प्रतिज्ञातं कर्तरि षष्ठी अक्तश्च वर्तमान सा षष्ठी तदैव भविष्यति यदा कश्चन धातुः अक्ता प्रत्ययः अतएव विस्फोरयति यत् आप धातुः शन प्रत्ययः एवंच वर्तमाने कर्मणि प्रत्ययः मति बुद्धि पूजार्थेभ्यः। अग्रे कथयति मति बुद्धि मतिरपि यदि बुद्धिः मति इत्यस्य अर्थः बुद्धिः स्यात् तर्हि बुद्धेः पृथक् ग्रहणं व्यर्थं स्यात्। अग्रे कर्म अक्ता प्रत्यय विधायकस्य सूत्रस्य विवरणं करोति मतिः इच्छा बुद्धेः पृथक् ग्रहणात् मति बुद्धि पूजार्थेभ्यः इति सूत्रेण अत्र मतिः इच्छा वर्तते। यदि मति बुद्धयोः ऐक्यं स्यात् तदा एकेन एकस्य गतार्थत्वम् एकग्रहणं भिन्नं स्यात्। एवंच तत्र यदि मति इत्यस्यापि बुद्धिः स्यात् ज्ञानमर्थः स्यात् तदा आप धातोः सन प्रत्यये ज्ञानार्थकत्वाभावात् अक्ता प्रत्ययः नागच्छेत्। तत्र नागेश भट्टः विचारयन्तु कथं कथयति आप मतिः इच्छा बुद्धेः पृथक् ग्रहणात्। यदि मतिः इत्यस्यापि अर्थः बुद्धिः स्यात् अब बुद्धिग्रहणं केवलम् अदृष्टफलकं स्यात् तदा आपनोतेः सनन्तात् यह अक्ता प्रत्ययः इष्टः स न भविष्यति। कथम इच्छार्थकोऽयं धातुः न बुद्ध्यर्थकः न ज्ञानार्थकः। अतएव कथयति अत्र सूत्रे मतिः इच्छा बुद्धेः पृथक् ग्रहणात्। मति शब्दस्य बुद्धिरपि अर्थः किन्तु अत्र बुद्धिः अर्थः नाभिप्रियते नाङ्गीक्रियते इति। तत्र किं प्रमाणं मतिबुद्धि पूजार्थेभ्यः इत्यस्मिन् सूत्रे मति इत्यस्य अर्थः इच्छा बुद्धेः पृथक् ग्रहणात् इत्यत्र किं प्रमाणं तदा कथयति नागेश भट्टः इत्याकारः आकरः मतिः इच्छा बुद्धेः पृथक् ग्रहणात् इत्याकरः। तर्हि मतिः इच्छा इति तत्र आकरः। भगवान् भाष्यकारः मति शब्द सूत्रस्य यदा भाष्यं करोति मति बुद्धि पूजार्थेभ्यः इति सूत्रस्य यदा भगवान् भाष्यकारः भाष्यं करोति तदा स्वयमेव भाष्यकारः एवं लिखति स्वकीय कंठरवेण स्वकीयेनैव कंठेन एवं वदति यत् मतिः इच्छा बुद्धेः पृथक् ग्रहणं। किमर्थं मतिग्रहणं बुद्धिग्रहणेन गतार्थत्वात् एतत् सर्वम् आशंक्य भगवान् भाष्यकारः तत्र उक्तं मतिः इच्छा तद्भाष्य प्रामाण्यात् अत्र मति शब्देन इच्छार्थः इच्छारूपार्थः गृहीतव्यः। अस्मादेव कारणात् ईप्स धातुः इच्छार्थकः इच्छा इच्छार्थको अयं धातुः अतएव अक्ता प्रत्ययः। यदि अक्ता प्रत्ययः आगतः तर्हि ईप्सित शब्दः निष्पन्नः। यदि ईप्सित शब्दः निष्पन्नः तर्हि ईप्सितम् इत्यस्य विवरणं किम्। यथा पाचकः इत्यस्य विवरणं भवद्भिः क्रियते पचति पच धातोः पाकव्यापारः ती प्रत्ययस्य अर्थः कर्ता तथैव पाचकः इत्यत्रापि विव्रियमाणस्य
विवरण विव्रियमाणयोः समानार्थकत्वं। पाचकः इत्यस्य विवरणं पचति, तत्र विवरणे पच धातुः ती प्रत्ययः, पच धातोरर्थः विक्लित्य अनुकूलव्यापारः, ती प्रत्ययस्य अर्थः कर्ता आश्रयः पाककर्ता, तथैव पाचकः विव्रियमाणस्यापि अर्थः पाककर्ता। विवरण विव्रियमाणयोः समानार्थकत्वं। तर्हि अत्रापि ईप्सित शब्दस्य विवरणं किं? येन विव्रियमाणस्य अर्थः निश्चितः स्यात्। तर्हि ईप्सित शब्दस्य विवरणं वर्तते आप्तुम् इष्यमाणम्, आप्तुम् इष्टम् इष्यमाणं वा। तर्हि आप्तुम् इष्टम् ईप्सितम् इति विवरणम्। अतएव कर्मणि अक्ता प्रत्ययं विधाय नागेश भट्टः अग्रे कथयति एवंच। एवंच इत्यस्य अर्थः कर्मणि अक्ता प्रत्यये सनन्तात् धातोः कृते सति ईप्सित शब्दस्य निष्पन्ने जाते एतस्य विवरणम् आप्तुम् इष्यमाणम्। ईप्सितम् इत्यस्य विवरणम् आप्तुम् इष्यमाणम्। तर्हि आप्तुम् इष्यमाणम् ईप्सितम्। यथा पचतीति पाचकः, गच्छतीति गमकः, पठतीति पाठकः। तर्हि आप्तुम् इष्यमाणम् अग्रे लिखितमेव सूत्रे कर्म, आप्तुम् इष्यमाणं कर्म इत्यर्थः। संक्षेपेण सूत्रार्थः नागेश भट्टेन कृतः। आप्तुम् इष्यमाणम्, आप्तुम् इत्यत्रापि तुमुन् प्रत्ययः आप्तुम्। तर्हि आप्तुम् इत्यत्र यः आप्तिः वर्तते, यश्च धातुः वर्तते, तुमुन् प्रत्ययस्य प्रकृतिः यः आप धातुः वर्तते, तस्य अर्थः कः? तदा नागेशः कथयति आप्तिश्च अत्र सम्बन्धः। आप्तुम् इष्यमाणम् इत्यत्र यः आप्तिः धातुः यः वर्तते, आप्त्यर्थकः यः धातुः वर्तते, तस्य धातोरर्थः आप्तिः। आप्लि व्याप्तौ, व्याप्तिः आप्तिः। तर्हि आप्तिः इत्यस्य कः अर्थः? आप्तिर्नाम सम्बन्धः। तर्हि आप्तुम् इष्यमाणम् इत्यत्र आप्तुम् इत्यस्य अर्थः आप्तिः, यतोहि अयं तुमुन् प्रत्ययः भावे आगतः। तर्हि आप्तुम् इष्यमाणम्, इष्यमाणम् इत्यत्र इच्छोद्देश्यम्, इष्यमाणम् इत्यस्य अर्थः इच्छोद्देश्यम्, आप्तुम् इत्यस्य अर्थः आप्तिः। अतएव अग्रे लिखति आप्तिश्चात्र सम्बन्धः। यतोहि तुमुनणबुलौ क्रियार्थायां क्रियायां यः तुमुन् प्रत्ययः आगच्छति स भावे आगच्छति। अतः भावार्थकेन तुमुन् प्रत्यांतेन आप्तुं शब्देन आप्तिः अर्थः आगच्छति। सा आप्तिश्चात्र कीदृशी? कहा आप्तिः अत्र सम्बन्धः। यदि सम्बन्धः तर्हि सम्बद्धुम् इष्यमाणम् इत्यर्थः। संबद्धुम आप्तुम इष्यमाणम् इत्यस्य अर्थः संबद्धुम इष्यमाणम्। संबंधेच्छा विषयत्वम्, संबंधुम इष्यमाणत्वं नाम संबंध विषयिणी या इच्छा तद विषयत्वम्। तर्हि संबंधेच्छा विषयत्वम् आप्तुम इष्यमाणत्वम्, संबंध इच्छा विषयत्वम्। तर्हि संबंधेच्छा विषयत्वम् इत्यत्र संबंधः कः? यद् विषयिणी इच्छा यस्याः निरूपितत्वेन उद्देश्यतायाम् अन्वयः। तर्हि संबंधेच्छा विषयत्वम् आप्तुम् इष्यमाणत्वम्। तर्हि अत्र संबंध इच्छा विषयत्व एवं भूते आप्तुम् इष्यमाणस्य अर्थे कृते तत्र संबंधः कीदृशः? यतोहि यत्र करणाकांक्षा वर्तते। आप्तुम् इष्यमाणं केन आप्तुं, कथम आप्तुं, किमर्थम आप्तुं? तर्हि केन आप्तुम् इति करणाकांक्षा, किमर्थम आप्तुम् इति प्रयोजनाकांक्षा, कथम आप्तुम् इति कर्तव्यतायाः आकांक्षा। तर्हि आकांक्षा याः त्रैविध्यम् अत्र आगच्छति। प्रथमाकांक्षा करणाकांक्षा, केन आप्तुं। तदा करणाकांक्षायां सत्यां कर्णेन किं ग्राह्यं तदा कथयति कर्त्रा, कर्त्रा आप्तुम् इत्यत्र कथं? तदा कर्तृपदार्थ विशेषणीभूत व्यापार द्वारेण आप्तुं। कर्ता यदि संबंधुमिच्छति तदा केन
स्वकीय व्यापारेण स्वकीय व्यापार द्वारैव कमपि संबद्धुम इच्छति कर्ता यदि शुष्क तिष्ठति, यदि कश्चित् कर्ता न कमपि व्यापारं करोति केवलं शुष्कं तिष्ठति तदा आप्तुम इच्छा विषयत्व न भविष्यति। अतः कर्ता स्वकीय व्यापारेण आप्तुम इच्छति यम तम कर्म संज्ञकम्। तर्हि कर्ता स्वकीय व्यापारेण यदा आप्तुम इच्छति तदा अत्र व्यापारद्वारेण आप्तुम इच्छति। ये अयं व्यापारः कुतः अधिगतः, कथम् आगतः? तदा इदानीं चिन्तयामः यद् उपस्थितत्वात् व्यापारः आगतः। कथम् उपस्थितः? यतोहि कर्तृपदार्थः व्यापाराश्रयः, प्रकृतधातुपात्र प्रधानीभूत व्यापाराश्रयो नाम कर्ता। तत्र विशेषणतया कर्तृपदार्थ विशेषणीभूत व्यापारः तेनैव व्यापारेण तादृशं व्यापारं दूरीकृत्य कर्त्रा संबद्धुम इच्छति। एतत् सर्वं संदर्भम अर्थ विशेषं च मनस्सीकृत्य सिद्धांत कौमुद्यां परममूले महान वैयाकरणः दीक्षितः कथयति कर्तुः क्रियया क्रिया इत्यस्य अर्थः व्यापारेण। अयं व्यापारः कथं लब्धः? केन आप्तुमिच्छति करणाकांक्षया? तत्र करणाकांक्षायाः सत्त्वेन कर्तृपदार्थ विशेषणीभूतः व्यापारः उपस्थितः, उपस्थितत्वात् करणाकांक्षायाः पूर्तिर्भवति व्यापारेण। अतः कर्ता स्वकीय व्यापारेण स्वीयेन व्यापारेण जम आप्तुमिच्छति तस्य कारकस्य कर्म संज्ञा भवति इति सामान्यतया सिद्धांत कौमुद्यां वृत्तौ यादृशी वृत्ति आगता तस्याः वृत्तेरयम् अर्थः मन्येऽहं भवद्भिः सम्यक्तया अवगतम्। अतएव स्वयं नागेशभट्टः लिखति स च कर्तृपदार्थ विशेषणीभूत व्यापार द्वारकः। सच मने संबंधः, आप्तिश्च संबंधः, सच संबंधः विशेषणीभूत कर्तृपदार्थ विशेषणीभूत। कर्तृपदार्थः कः? प्रकृतधातुपात्र प्रधानीभूत व्यापाराश्रयः, तत्र विशेषणीभूतः व्यापारः। तादृशव्यापारद्वारकः सम्बन्धः ग्राह्यः। व्यापारं द्वारीकृत्य कश्चन सम्बन्धः ग्राह्यः। यदि व्यापारद्वारकः सम्बन्धः ग्राह्यः तत्र का वाचो युक्तिः? यद् व्यापारद्वारकः सम्बन्धः ग्राह्यः तदा नागेशभट्टः कथयति प्रत्यासत्तिन्यायेन। भवन्तः विचारयन्तु प्रत्यासत्तिन्यायः कः? प्रत्यासत्तिन्यायः उपस्थितं परित्यज्य अनुपस्थित कल्पने प्रमाणाभावः। अयं न्यायः प्रत्यासत्तिन्यायः। इदं स्वरूपं प्रत्यासत्तिन्यायस्य। यथा भवन्तः प्रकोष्ठे तिष्ठन्ति, गुडभक्षणस्य इच्छा भवतां यदि जाता, तत्र प्रकोष्ठे शर्करा वर्तते, गुडो नास्ति, किन्तु माधुर्य भक्षणस्य इच्छा जाता, किन्तु उपस्थितं किं? प्रकोष्ठे उपस्थिता तावत् शर्करा। तां शर्करां परित्यज्य यदि आपणे वयं गच्छामः तदा महान् दोषः। प्रथमं यत् उपस्थितं तद्ग्राह्यम्, अनुपस्थितस्य कल्पना न कर्तव्या। यदि अस्माकं पार्श्वे इदं वस्त्रम् उपस्थितं तर्हि आपणस्थस्य वस्त्रस्य कल्पना सम्प्रति न करणीया, यद् उपस्थितं तद्ग्राह्यम् इति लौकिकन्यायः। प्रत्यासत्तिन्यायः लौकिकन्यायः। लोके एतावान् व्यवहारः दर्शते। यत् आदौ उपस्थितं भवति तत् जनाः तं गृह्णन्ति, अनुपस्थितस्य कल्पना तदानीं न कुर्वन्ति। तथैव अत्र कर्तुः ईप्सिततमं कर्मत्रापि आप्तिश्च सम्बन्धः कस्य व्यापारद्वारकः। तर्हि यदि व्यापारद्वारकः सम्बन्धः कथं? यतोहि अयं व्यापारः कर्तृपदार्थे विशेषणतया उपस्थितः। तर्हि उपस्थितं व्यापारं परित्यज्य अनुपस्थितस्य द्वारकल्पने प्रमाणाभावः। अतएव नागेशभट्टः कथयति उपस्थित परित्यागे अनुपस्थित कल्पने मानाभावात्। नागेशः कथयति उपस्थित परित्यागे अनुपस्थित कल्पने प्रमाणाभावः। अतः अत्र व्यापारद्वारकः आप्तिः सम्बन्धः गृहीतव्यः। एवञ्च यदि व्यापारद्वारकः आपधात्वर्थ सम्बन्धः गृहीतव्यः तर्हि व्यापारद्वारकः कः सम्बन्धः? मया पूर्वम् उपपादितं व्यापारद्वारकः सम्बन्धः व्यापार विशिष्ट फलाश्रयत्वरूपः।
व्यापार विशिष्ट फलाश्रयत्व रूप संसर्ग यह आपधात्वर्थः सह व्यापार द्वारकः संबंधः। अतः कर्तुः इत्य कर्तृवृत्ति व्यापार विशिष्ट फलाश्रयत्वम् आपधात्वर्थ संबंधः तत्प्रकारिका इच्छा तद विशिष्टा इच्छा इति एतावान् अर्थः इदानीं मूल ग्रंथेन आगच्छति। जब मूलम ग्रंथम उपजीव्य मया दिनद्वयं यावत् सूत्रस्य व्याख्यानं कृतम् इदानीं तमेव उपजीव्यं यम उपजीव्यं गृहीत्वा व्याख्यानं दत्तवान् तदेव उपजीव्यम् इदानीम् अहं प्रतिपादयामि। तर्हि उपस्थित अनुपस्थितयोर्मध्ये उपस्थित परित्यागेन अनुपस्थित कल्पने प्रमाणाभावः। अतः व्यापारः कर्तृपदार्थ विशेषणीभूतः उपस्थितः तद्द्वारकः एव कश्चन संबंधः व्यापार विशिष्ट फलाश्रित्व रूपः ग्राह्यः। एवञ्च इत्यस्य अर्थः पुनः शेखरे आगच्छति। एवञ्च इत्यस्य तादृशे संबंधे कल्पिते जाते स्वनिष्ठ व्यापार प्रयोज्य फलेन संबंधः कः व्यापार प्रयोज्यम फलम प्रयोज्यम मध्ये आगतम मया किमुक्तं व्यापार विशिष्टं वैशिष्ट्यं च स्वप्रयोज्यत्वेन ग्रंथकारः प्रयोज्यत्वं निवेश्य वदति। यतोहि तमप प्रत्ययः तत्सूत्रे आगतः। तमवर्थः कः प्रयोज्यत्व रूपः संसर्गे प्रयोज्यत्वं तमप बलाद् आगच्छति। अतः तमवर्थमपि कुक्षीकृत्य नागेश भट्टः सूत्रार्थं भजति कर्ता स्वनिष्ठ व्यापार प्रयोज्य फलेन स्वनिष्ठ कर्तृवृत्ति व्यापार प्रयोज्य फलेन कर्ता संबंधुम इष्यमाणं यथा देवत चैत्रः तण्डुलं पचति। अत्र कर्ता चैत्रः तदवृत्ति व्यापारः विक्लित्यनुकूल व्यापारः व्यापार प्रयोज्यं फलं विक्लित्तिः प्रयोज्यत्वं जन्यत्वं जन्यजन्यत्वम् उभय साधारणम् चैत्रवृत्ति व्यापार जन्या च विक्लित्तिः। अतः विक्लित्तिः व्यापार प्रयोज्या। अतः कर्तृवृत्ति व्यापार प्रयोज्यं फलं विक्लित्तिः तेन तया विक्लित्या संबद्धुम् इष्यमाणं कः वर्तते संबद्धुम् इष्यमाणम् ओदनः संबद्धुम् इष्यमाणः। अतः ओदनस्य कर्म संज्ञा संबद्धुम् इष्यमाणं संबंधेच्छा संबंध विषयिणी इच्छा विषयत्वं। तर्हि संबंध विषयिणी इच्छा विषयत्वमे इच्छायाः स्वरूपं किमस्ति? अयम् ओदनः चैत्रः इच्छति संबद्धुं किम् अयम् ओदनः मद वृत्ति व्यापार प्रयोज्याया विक्लित्तिः तद विक्लित्याश्रयः अयम् ओदनः भवतु इत्याकारिका इच्छा। इच्छीयोद्देश्यता ओदने वो इच्छ्योद्देश्यताशाली ओदनः। अतः ओदनस्य कर्मत्वे जाते कर्मणि द्वितीया सूत्रेण द्वितीया भवति एतावता च तण्डुलं पचति इत्युदाहरणम् आगतम्। अतएव नागेश भट्टः स्वयमेव लिखति यथा तण्डुलं पचति नागेशेन उक्तं मया नोच्यते। सूत्रे मूले एव मूलं पठामि नागेशः कथयति यथा तण्डुलं पचति कर्ता स्वनिष्ठ व्यापार प्रयोज्य फलेन संबंधुम् इष्यमाणम् इति रीत्या यथा तण्डुलं पचति चैत्रः। तर्हि चैत्रवृत्ति व्यापारः विक्लित्यनुकूल व्यापारः व्यापार प्रयोज्यं फलं विक्लित्तिः विक्लित्या किमिच्छति संबंधुम् अयम् ओदनः मदवृत्ति व्यापारजन्य विक्लित्याश्रयो भवतु इत्याकारिका इच्छा इच्छोद्देश्यताशाली ओदनस्य कर्मत्वे द्वितीया तण्डुलं पचति इति वाक्यस्य सिद्धिः इति नागेशस्य तात्पर्यम्। एवञ्च विक्लित्याश्रयस्य कर्म संज्ञा भवति किन्तु एकं वाक्यं यथा तण्डुलं पचति तथैव एकं वाक्यं नागेश भट्टः पुनः मूले एव लिखति स्तोकं पचति शोभनं पचति स्तोकं पचति। कश्चन चैत्रः पाककर्ता बहु न पचति अल्पं क्षुत् वर्तते अत्यन्तम् अल्पं क्षुत् वर्तते तस्मात् अल्पं पचति यस्य तात्पर्यं स्तोकं पचति। स्तोक पाकद्वारैव तस्य क्षुन्निवृत्तिः भविष्यति। यदि स्तोकं पचति तर्हि विक्लित्य स्तोक पदार्थयोर्मध्ये कश्चन भेदः नास्ति। विक्लित्य पदार्थयोर्मध्ये कश्चन भेदः नास्ति। विक्लित्तिः एव स्तोकः स्तोक एव विक्लित्तिः।
तर्हि स्वयं स्तोकं पचति इत्यत्र अस्तोकम इत्यत्र द्वितीया अस्ति। तर्हि विक्लित्तिः विक्लित्याश्रयः कथं भविष्यति? अस्तोक रूपा या विक्लित्तिः, अस्तोका भिन्ना या विक्लित्तिः, तदनुकूलः यः व्यापारः। तर्हि अस्तोकस्वरूपा यदि विक्लित्तिः तर्हि स्वयं विक्लित्तिः विक्लित्याश्रयः कथं भविष्यति? यदि कर्तृवृत्ति व्यापारेण अयम् अस्तोकः विक्लित्याश्रयो न भविष्यति विक्लित्तिस्वरूपत्वात्, तर्हि एतस्य स्तोकादेः कर्मसंज्ञा कथं भविष्यति? कर्मसंज्ञायाः अभावे कर्मणि द्वितीया सूत्रस्य अप्रवृत्तौ अस्तोकं पचति वाक्यस्य अन्वाख्यानं साधु अन्वाख्यानं कथं भविष्यति इति नागेशस्य आशंका। जाम आशंकां स्वीकृत्य इदानीम् उत्तरयति। सः कथयति फलस्यापि व्यपदेशीयोद्भावेन फलाश्रयत्वम्। फलमपि फलाश्रयो भवति। यद्यपि स्तोक विक्लित्तयोर्मध्ये न कश्चन अभेदातिरिक्तः समभेदेव तद्रूपेव, तर्हि स्वयमेव स्तोकस्वरूपा विक्लित्तिः विक्लित्याश्रयो कथं भविष्यति? तदा कथयति व्यपदेशीयोद्भावेन। यतोहि कश्चन अन्यः अस्त्येव नहीं आश्रयः ओदनादिः, ओदनादेरभावे विक्लित्तिः स्वयमेव विक्लित्याश्रयः व्यपदेशीयोद्भावेन। व्यपदेशीयोद्भावेन स्वयं विक्लित्तेः विक्लित्याश्रयस्य विक्लित्ति संबंधित्वस्य सत्वात् तस्य कर्म संज्ञा भविष्यति। सत्यां कर्म संज्ञायाम् अस्तोकं पचति इति वाक्ये द्वितीया आगमिष्यति। अतएव नागेशभट्टः कथयति फलस्यापि व्यपदेशीयोद्भावेन फल संबंधित्वात् इत्यस्य अर्थः फलाश्रयत्वात् कर्मत्वम्। अतएव तत्समानाधिकरणे विक्लित्ति समानाधिकरणे विक्लित्ति अभेदान्वयी अस्तोके, तो विक्लित्ति अभेदान्वयी अस्तोके द्वितीया जेन स्तोकं पचति इत्यादौ कर्मत्व सिद्धिः। एतावता कर्मत्व सिद्धिः जाता। तस्मात् नागेशभट्टः इदानीं तावत् सर्वम् उपपादितवान्। कथं तत्र व्यापारः आगतः, कथं सम्बन्धः आगतः, कथं प्रयोज्यत्वम् आगतं, कथं तावत् ईप्सित शब्दः नाभिप्रेतपरः अपितु क्रियापरः। एतत् सर्वं तावत् नागेशभट्टेन महता वैदुष्येण सप्रमाणं व्याख्यातम्। इदानीं मया यथासम्भवं भवतां पुरतः उपस्थापितं मन्येऽहम्। अहम् अत्रैव विरमामि। सर्वान् नमस्करोमि। धन्यवादाः। नमस्काराः।